ધોરણ 9 સંસ્કૃત શ્લોક ગાન આપણે કરીએ જે પરીક્ષામાં પૂછાય છે। 4 ગુણના શ્લોકો અહીંયા છે જેને આપણે ગાવાનો પ્રયત્ન કરીએ। પદ્યપાઠ 1 માંથી 3 શ્લોકો આવે છે, જોઈએ આપણે। ઓમ અગ્નિમિડે પુરોહિતમ यज्ञस्य देवं ऋत्विजं होतारं रत्नदातमं नमः शंभवाय च मयोभवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च वयं त्वां स्मरामो वयं त्वां भजामो वयं त्वां जगत्साक्षिरूपं नमामः सदेकं निधानं निरालम्बमीशं भवाम्भोधिपोतं शरण्यं व्रजामः भोधिपोतं शरण्यं व्रजामः। पद्यपाठ 5 માંથી 2 શ્લોકો છે, જોઈએ। चलं वित्तं चलं चित्तं चले जीवित यौवने चलाचलमिदं सर्वं कीर्तिरेव हि जीवति दरिद्राय धनं देयं ज्ञानं देयं जडाय च पिपासिताय पानीयं क्षुधिताय च भोजनं। पद्यपाठ 11 नास्ति जातु रिपुर्नाम मित्रं नाम न विद्यते व्यवहाराच्च जायन्ते मित्राणि रिपवस्तथा आत्मरक्षण तंत्राणां सुपरीक्षित कारिणां आपदो नोपपद्यन्ते पुरुषाणां स्वदोषजा। पद्यपाठ 12 शनै पंथा शनै कंथा शनै पर्वत लंघनम शनै विद्या शनै वित्तम पंचैतानि शनै शनै नास्ति मेघसमं तोयं नास्ति मेघसमं तोयं नास्ति चात्मसमं बलं नास्ति चात्मसमं बलं नास्ति चक्षुसमं तेजो
नास्ति धान्यसमं प्रियं प्रभूतमल्पकार्यं वा यो नरः कर्तुमिच्छति सर्वारम्भेन तत्कुर्यात् सिंहादेकं प्रकीर्तितं प्राप्तासि स्वल्पसन्तुष्टः सुनिद्रः शीघ्रचेतनः प्रभुभक्तश्च शूरश्च ज्ञातव्याः स्वगुणा हि षट्